पुष्पै पूजयामि। ओम सुमुखाय नमः, एकदन्ताय नमः, कपिलाय नमः, लंबोदराय नमः, विकटाय नमः, विघ्नराजाय नमः, धूमकेतवे नमः, गणाध्यक्षाय नमः, बालचन्द्राय नमः, गजाननाय नमः, वक्रतुण्डाय नमः, शूर्पकर्णाय नमः, हेरम्बाय नमः, स्कन्धमूर्धजाय नमः। ओम या पलनेल्या आवस्वाय जवस्ते प्रहासवृदोदा साराम जन्मगमसः फलागस्कंदर्पयामि। ओम दत्संजारावृणेमहे राजं यज्ञाय राजं यज्ञमने स्वस्तिरस्नः स्वस्तिर्मानुषेभ्यः ओर्दन्दयादवे सदा सन्नास्तद्वमने सुन्दरस्वरे। ओम शांति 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 सहस्राज्ञं सहस्रवाद अवापं दस्तदा वृद्वा अत्यदष्टं दशाङ्गलं परिषेवेदगं सर्वमः यद्भातं दत्तवयाः। ओम भर्गवस्वः ओम दत्सवितुर्वरेण्यं भर्ग ओम भर्गवस्वः ओम दत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। आवश्यस्केला नारिकेलगति महानैवेद्यं समर्पयामि। मध्ये मध्ये उदकपानीयं समर्पयामि। पूर्वाभवसन्दर्पयामि उत्तराभवसन्दर्पयामि। ताम्बूलं भोगीफलस्य कर्पूरैर्नागवल्ली तलेर्दः तजोनयुक्तं ताम्बूलं प्रविष्टवान् ब्रह्मणोपहरते महागणाधिपतये नमः। कर्पूरमङ्गल नीराजनं दर्शयामि। बोलो गजानंद महाराज की बोलो गजानंद महाराज की आनंद कर्पूर ఇప్పుడు ముందుగా नीराजनं दर्शयामि। मंगलं गणनाथाय मंगलं हरसुने मंगलं विघ्नराजाय विघ्नहस्तेतु मंगलं महागणाधिपतये नमः। आनंद कर्पूर मंगल नीराजनं दर्शयामि। ओम तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ఇప్పుడు ముఖ్యమంత్రి గారి సందేశం ఇస్తారు. వినాయక చవితి శుభ సందర్భంగా తెలంగాణ ప్రజలకు అందరికీ రాష్ట్ర ప్రజలందరికీ కూడా